येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीम् अद्य वयं ह्यस्तनविषयः गतवर्गे वयं चर्चां कृतवन्तः। तथा युक्तं च अनीप्सितम् इति सूत्रमासीत्। तत्र तस्य पूर्णविवरणं मया कृतं। भवन्तः स्मरन्ति कथं भवति इति तस्मिन् विषये। अर्थात् यदा ईप्सिततमवत् क्रियया अत्र किं भवति? ईप्सिततम अत्र अत्र पूर्वं तत्र दत्तमस्ति ईप्सिततमं कर्म भवति इति पूर्वसूत्रेण उक्तं। तदित्थं भक्तः गङ्गां स्पृशति इति उदाहरणेन सह अहम् एतत् प्रतिपादितवान्। इदानीं वयम् अग्रे गच्छामः। तर्हि ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं कर्मसप्ञं स्यात् इति तस्य विवरणम् अभवत्। तदनन्तरं तत्र भक्तः गंगां स्पृशति इत्यत्रापि स्पर्शक्रिया अस्ति। ग्रामं गच्छन् तृणं स्पृशति इत्यत्रापि स्पर्शक्रिया अस्ति। उभयत्र भेदः नाम प्रथम उदाहरणे मम गंगास्पर्शः भवतु इति इच्छापूर्वकव्यवहारः तत्र अस्ति, ईप्सिततमत्वम् अस्ति। परन्तु द्वितीये उदाहरणे प्रथम उदाहरणे गंगा ईप्सिततमा अस्ति। तृणं स्पृशति इत्यत्र तु पान्थस्य तृणं स्पृशामि इति इच्छा नास्ति। तदापि तत्र क्रियाजन्य तत्र फलाश्रयत्वं भवति। तेन कारणेन तत्र तृणस्य कर्मसप्ञं भवति। तावत्पर्यन्तम् अस्माभिः गतदिवसे एतदपि ईप्सिततमवत् सर्वम् अत्र भवति इच्छां विना इत्यर्थः। तेन कारणेन तत्र किं भवति? तत्र एतदपि भवति किम्? अत्रापि किं भवति? पान्थः ग्रामं गच्छन् तृणं स्पृशति इत्यत्र ग्रामः ईप्सिततमः, अत एव कर्तुरीप्सितमं कर्म इति सूत्रेण अत्र कर्मसप्ञाम् उदासीनं यतः तृणस्पर्शः गमनसमये नान्दरीयकतया भवति। एतत् सर्वं मया विवृतं। तस्य तृणस्य उदासीनत्वेपि इच्छां वर्जयित्वा ईप्सितमवत् सर्वमस्ति इति कर्मसप्ञा भवति इति ज्ञेयम् इति तावत्पर्यन्तं वयं गतदिवसे चर्चां कृतवन्तः। तदनन्तरं पुनः तस्मिन्नेव विषये द्वितीयम् एकम् उदाहरणमपि अस्माभिः दृष्टं। तदस्ति विषं भुङ्क्ते इति। तत्र विषं भुङ्क्ते इति अस्ति एकम् उदाहरणं। विषं भुङ्क्ते इत्यत्र एक क्रिया कर्म कर्तृपदम् अस्माभिः योजनीयं। तर्हि यदा अस्माकं पुस्तके विषं भुङ्क्ते इत्येव अस्ति, तर्हि तत्र विषं भुङ्क्ते इत्युक्ते देवदत्तः विषं भुङ्क्ते इति अस्ति। तत्र किमस्ति? देवदत्तः विषं भुङ्क्ते इत्यत्र तु यदा वैरिणा यदा कोऽपि शत्रुः देवदत्तं मारयामि इति कृत्वा निगृह्यमाणः अनिच्छन्नपि विषं भुङ्क्ते, तदा इदम् उदाहरणम्। अर्थात् सन्दर्भः एषः। तस्य विषभोजने रुचिः नास्ति, परन्तु केनापि बलेन तस्य मुखे विषं स्थापयित्वा मारयितुम् इच्छति। तर्हि तस्मिन् सन्दर्भे सः विषं भुङ्क्ते। तर्हि देवदत्तः ओदनं भुङ्क्ते इति उदाहरणमस्ति। तत्र भुजधातोः अर्थः किमस्ति? गलबिल अध संयोगरूपं फलम्। अर्थात् मुखे स्थापयति, गलबिलद्वारा अधः गच्छति। तदेव वस्तुतः भुङ्क्ते इत्यस्य धातोः फलम्। अर्थात् अथ संयोगः भवति, उदरपर्यन्तं तद् गच्छति इति संयोगरूपं फलम्। तदनुकूलव्यापारः इति भुङ्क्ते इत्यस्य भुज धातोः फलं नाम गल बिल द्वारं। गल इति कण्ठः, गल बिल इति कण्ठे यद्वारं, तेन द्वारा अथ संयोगः भवति भोजनस्य। तदेव वस्तुतः भुङ्क्ते इत्यस्य अर्थः, फलं। तदनुकूलव्यापारः। तर्हि गल बिल अथ संयोगरूप फलाश्रयत्वेन इष्यमाणः अत्र ओदनः। अर्थात् तत्र इष्यमाणः ईप्सिततमः, अतः तस्य कर्मसप्ञा भवति। यथा भवति
तत्र विषं भुङ्क्ते इत्यत्रापि प्रक्रिया तु सा एव। तत्र विषं भुङ्क्ते इत्यत्रापि इच्छायाः अभावे अपि गलबिल अध संयोगरूपफलाश्रयत्वात् विषस्य कर्मसंज्ञा अनेन सूत्रेण भवति। केन सूत्रेण? तथा युक्तं च अनीप्सितम् इति सूत्रेण भवति। प्रक्रिया समाना एव। देवदत्तः ओदनं भुङ्क्ते इत्यत्रापि फलं व्यापारः समानः। देवदत्तः विषं भुङ्क्ते इत्यत्रापि फलं व्यापारः समानः। परन्तु एकत्र इच्छया तत् करोति, अपरत्र अनिच्छया करोति इति भेदः। तर्हि ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि, तादृश अनीप्सितमपि किं भवति? तत्र कर्मसंज्ञकं भवति इति तस्य कथनस्य आशयः। अतः विषस्य द्वेषत्वे अपि इच्छां विना वर्जयित्वा ईप्सिततमवत् सर्वमस्ति इति कर्मसंज्ञा भवति इति ज्ञेयम् इति तस्य सादृशं सामान्यं विवरणम् अस्ति। तदनन्तरं पुनः वयम् अग्रे एतदेव वयं गतदिवसे चर्चां कृतवन्तः। पश्यतु, ईप्सिततमवत् क्रियया युक्तम् अनीप्सितमपि कारकं तत्र किमस्ति? कर्मसंज्ञं स्यात्। अत्र पश्यतु, ग्रामं गच्छन् तृणं स्पृशति चैत्रः, ओदनं भुञ्जानो विषं भुङ्क्ते। सः देवदत्तः ओदनं भुञ्जानः, अर्थात् ओदनेन सह विषं योजयित्वा केनापि दत्तं। तर्हि ओदनं भुञ्जानः विषं भुङ्क्ते। तत्र ओदनं तु इच्छा अस्ति, तथा इच्छा ओदनं भुङ्क्ते इत्यत्र तु न भवति। परन्तु विषभोजने रुचिः नास्ति, इच्छा नास्ति। परन्तु तद् युक्तमस्ति इति कृत्वा, तद्वदस्ति इति कृत्वा किं भवति? ओदनं भुञ्जानो विषं भुङ्क्ते इति विषशब्दात् तथा युक्तं च अनीप्सितम् इति सूत्रेण कर्मसंज्ञा भवति। अनन्तरं तत्र किं भवति? कर्मणि द्वितीया, सर्वत्र कर्मणि द्वितीया इति द्वितीया विधायकसूत्रं, कारकद्वितीया विधायकसूत्रम् एकमेव, उपपदद्वितीया विधायकसूत्राणि अन्यानि सन्ति। परन्तु कारक द्वितीया विधायकसूत्रम् एकमेव अस्ति, कर्मणि द्वितीया इति। अत्र कर्मणि द्वितीया भवति ओदनं भुञ्जानो विषं भुङ्क्ते इति। तर्हि अग्रिमम् उदाहरणम् तत्र तावदेव तस्मिन् विषये वक्तव्यमस्ति। इदानीं तावदुक्त्वा वयम् अग्रे गच्छामः। सूत्रं तथा युक्तं च अनीप्सितम् इति सूत्रस्य विवरणम् अत्र समाप्तम्। इदानीम् अग्रिमं सूत्रमस्ति अकथितं च इति एकं सूत्रमस्ति। अकथितं च इति सूत्रमस्ति। अत्र सूत्रस्य विवरणात् पूर्वम् अहं कानिचन उदाहरणानि दर्शयामि। अत्र भवतां पुरतः कानिचन उदाहरणानि सन्ति। तत्र पश्यतु, गोपालः गां दोग्धि पयः, गां दोग्धि पयः। वयं तत्र एक कर्तृपदं योजितवन्तः। भवतां पुस्तकेपि गां दोग्धि पयः इति उदाहरणं दृश्यते। वामनः बलिं याचते वसुधाम् इति अस्ति। तत्र सर्वत्र क्रियापदम् अस्माभिः अत्र योजितम्, अन्य सर्वं पुस्तके अस्ति। तत्र एतानि उदाहरणानि तत्र अग्रिमसूत्रस्य उदाहरणेषु एतानि उदाहरणानि सन्ति। केवलम् अवगमन सरलतायै वयं तत्र किं कृतवन्तः? यत्र एकं कर्तृपदं तत्र वयं योजितवन्तः। गुरुः बालं धर्मं ब्रूते इति अपरम् उदाहरणम् अस्ति। तदनन्तरं पुनः कृषीवलः अजां ग्रामं नयति इति अग्रिमम् उदाहरणम् अस्ति। एवं कानिचन उदाहरणवाक्यानि अत्र दत्तानि सन्ति। एतेषां वाक्यानां वैशिष्ट्यं नाम एतेषु वाक्येषु भवन्तः द्रष्टुं शक्नुवन्ति अत्र क्रियापदद्वयमस्ति। एतेषु वाक्येषु कर्मपदं, क्रियापदं न कर्मपदं द्वयमस्ति। तत्र पश्यतु, प्रथम उदाहरणे तत्र गाम् इत्यपि कर्मपदमस्ति। तदनन्तरं पुनः तत्र पयः इत्यपि कर्मपदमस्ति। गाम् इति द्वितीया एकवचनं, पयः इत्यपि द्वितीया एकवचनं।
वामनः बलिं याचते वसुधाम् इत्यत्रापि बलिम् इति वसुधाम् इति कर्मपदद्वयम्। माणवकं पन्थानं पृच्छति इत्यत्र माणवकं पन्थानं, बालं धर्मं ब्रूते इत्यत्र बालं धर्मं, कृषीवलः अजां ग्रामं नयति इत्यत्र अजां ग्रामम् इति अन्यानि उदाहरणानि अपि तत्र सन्ति। परन्तु एतावत् किञ्चित् उपलक्षणरूपेण वयम् एतानि उदाहरणानि अत्र स्वीकृतवन्तः। अन्य उदाहरणानि पश्यामः। तत्र इदानीं पश्यामः, तर्हि अत्र वैशिष्ट्यं नाम अत्र एतानि वाक्यानि द्विकर्मकवाक्यानि भवन्ति। अत्र कर्मद्वयम् अथवा एतेषां वैशिष्ट्यं कर्मद्वयमस्ति इति कृत्वा, तर्हि कर्मद्वयं कथं भवति इत्यस्य विवरणमस्ति अग्रिमसूत्रम् अकथितं च इति। अग्रिमं सूत्रम् अकथितं च इति तत्र सूत्रमस्ति। सूत्रम् अकथितं च इत्यत्र किं भवति? अकथितम् इत्युक्ते तस्य अर्थं विवरण अर्थस्य तत्र द्विपदं सूत्रमस्ति। अकथितम् अनन्तरं च इति द्विपदं सूत्रमस्ति। तत्र अकथितशब्दस्य विवरणं करोति अपादानादि विशेषैः अविवक्षितम् इति। अकथितम् इत्युक्ते अविवक्षितम् इत्यर्थः। अकथितम् इति विवक्षितं नास्ति इत्यर्थः। यत्र विवक्षा नास्ति तद् अविवक्षितम् इति। विवक्षा नाम वक्तुः इच्छा। विवक्षायाः अर्थः अस्ति वक्तुः इच्छा, विवक्षा। यत्र विवक्षा नास्ति अथवा वक्तुः इच्छा नास्ति, विवक्षातः कारकाणि भवन्ति इति नियमः। विवक्षातः कारकाणि भवन्ति। तत्र विवक्षायाः महत्त्वपूर्णम् एतदस्ति। तर्हि अकथितं च इत्यत्र किं भवति? चकारग्रहणेन तत्र पुरसूत्रात् कर्मपदस्य अनुवृत्ति भवति। कारकम् इति अधिकारः अपि अस्ति। पुरसूत्रं नाम कर्तुरीप्सिततमं कर्म इति वयं सूत्रं पठितवन्तः। तस्मात् सूत्रात् कर्म इति अनुवर्तते, कारकम् इत्यधिकारः। तर्हि तत्र सूत्रार्थः भवति यदि अपादानादि इति अस्ति, अपादानादि विशेषैः अविवक्षितं। कुत्रचित् वाक्ये कस्यचित् अपादानकारकस्य अथवा संप्रदानकारकस्य अथवा अधिकरणकारकस्य अथवा कर्मकारकस्य करणकारकस्य कर्तृकारकस्य वा तत्र इति तत्र कारक हेतु अपि भवति। तर्हि एवं कारकाणि षड् कारकाणि अनन्तरं हेतु च हेतु अपि भवति। एतेषां यदा अविवक्षा भवति, कर्ता यदि तं अपादानकारकरूपेण तस्य विवक्षा नास्ति अथवा संप्रदानकारकरूपेण तद् वक्तुं न इच्छति, विवक्षा नास्ति, तादृशस्थाने तत्र किं भवति? तत्र अविवक्षितं कारकं कर्मसप्ञं स्यात् इति तस्य विवरणमस्ति। एतद् वस्तुतः एवमस्ति। अर्थात् अपादानकारकम् अस्ति वस्तुतः, परन्तु वक्तुः अपादानकारकस्य विवक्षा नास्ति। अर्थात् तत्र विवक्षितं नास्ति। विवक्षितं नास्ति चेत् तत्र कर्मसंज्ञा भवति इति अस्ति। अर्थात् अपादानस्य स्थाने कर्मसंज्ञा भवति, संप्रदानस्य स्थाने कर्मसंज्ञा भवति, करणस्य स्थाने संप्रदानसंज्ञा भवति, कर्तुः स्थाने संप्रदानसंज्ञा भवति। एवं तत्र अन्येषाम् इतरेषां कारकाणां तत्र अविवक्षायां कर्मसंज्ञा भवति इति नियमः अस्ति। तस्मात् तत्र एतेषां तत्र एवं कर्मसंज्ञा विधीयते इत्यनेन एते प्रयोगाः तत्र द्विकर्मकप्रयोगाः इत्युच्यते। अर्थात् एतस्य सूत्रस्य प्रवृत्ति कुत्र भवति? द्विकर्मकस्थले एतस्य सूत्रस्य प्रवृत्ति भवति। यस्मिन् वाक्ये कर्मद्वयं भवति तत्र एतस्य प्रवृत्ति भवति। तत्र एवमस्ति कर्मद्वयं
एकं कर्म प्रधानकर्म इत्युच्यते। प्रधानं कर्म अर्थात् कर्तुरीप्सिततमं कर्म इति सूत्रेण यत्र कर्म भवति, यस्मात् पदात् कर्मसंज्ञा भवति, तत् किमस्ति? प्रधानं कर्म इत्युच्यते। तदेव अस्य प्रवृत्तिः यत्र भवति, अस्य प्रवृत्तिः इत्युक्ते अस्य सूत्रस्य प्रवृत्ति, अकथितं च इति सूत्रस्य प्रवृत्ति यत्र भवति तत्र कर्तुरीप्सिततमं कर्म इति सूत्रेण एव सिद्धं किं भवति? प्रधानं कर्म भवति, अन्यत् भवत्येव। एकं प्रधानं कर्म तु भवत्येव। तादृशकर्मणा युक्तम्, अर्थात् तेन तादृशकर्मणा युक्तम् अपादानं, सम्प्रदानम् अथवा अधिकरणं वा भवति। तत्र किं भवति? तत्र अपादानत्वेन अविवक्षित्वा कर्मत्वेन विवक्षायां कर्मसंज्ञा भवति। अर्थात् तत्र मूलतः अपादानमस्ति, परन्तु अपादानस्य स्थाने तत्र किं भवति? अविवक्षा भवति, अनन्तरं तत्र कर्मत्वेन विवक्षा भवति। तर्हि तादृशस्थाने कर्मसंज्ञा भवति। अनेन सूत्रेण यस्य कर्मसंज्ञा तद् गौणं कर्म इति उच्यते। एतस्य सिद्धान्तः। परन्तु एतस्य वस्तुतः प्रयोगे कथं भवति? प्रयोगस्य का भूमिका कथं भवति इति वयं किञ्चित् उदाहरणेन तत् पश्यामः। पश्यतु, प्रथमम् उदाहरणम् अस्ति गां दोग्धि पयः इति अस्ति। तत्र फलमस्ति, इदानीं पश्यामः, अग्रे गच्छामः। गोपालः गां दोग्धि पयः इति वाक्यम्। अस्मिन् वाक्ये भवन्तः पश्यन्तु, दुह् धातु, दोग्धि इत्यत्र दुह् धातु। दुह् धातोः अर्थः कः? दोहनं करोति इत्यर्थः। इत्युक्ते द्रव द्रव्य विभागः भवति। दुग्धं नाम द्रवद्रव्यं, तस्य विभागः भवति धेनोः अथवा गोः। सत्यं खलु? तत्र विश्लेषः भवति, कारणं गवि अस्ति दुग्धं, तस्य विश्लेषः भवति, इत्युक्ते विभागः भवति दोहनक्रियायां। तदनुकूलव्यापारः च इति दोग्धि इत्यस्य वाक्यार्थः, शब्दबोधः किमस्ति? द्रव द्रव्य विभागरूपं फलं, तदनुकूलः व्यापारः च इति तस्य अर्थः अथवा शब्दबोधः। अत्र पश्यतु, विभागरूप फलाश्रयत्वात् विभागः कस्य भवति? पयसः भवति। विभागः पयसः भवति। कस्य विभागः भवतु इति कृत्वा करोति कार्यं दोहनक्रिया? दुग्धस्य। अर्थात् तत्र इच्छा अस्ति। कुत्र इच्छा अस्ति? दुग्धे, पयसि। विभागरूप फलाश्रयत्वात् पयसः किं भवति? कर्तुरीप्सिततमं कर्म इत्यनेन कर्मत्वं। किमर्थं? पयः अत्र ईप्सिततमम् अस्ति इति कृत्वा, ईप्सिततमम् अस्ति इति कृत्वा कर्तुरीप्सिततमं कर्म इति सूत्रेण अत्र कर्मसंज्ञा भवति, राइट? कर्मत्वं भवति। अत एव अस्य मुख्यकर्मत्वं। कारणम् अस्मिन् वाक्ये मुख्यं कर्म किं भवति? पयः भवति। कारणं कर्तुः देवदत्तस्य क्रियया, दोहनक्रियया सम्बद्धुम् इष्टतमम् अस्ति दुग्धं। तेन कारणेन पयः, तस्मात् पयसः मुख्यकर्मत्वम् अस्ति इति एकस्य कर्मणः विवरणं जातम्। इदानीं द्वितीयकर्म अस्ति गाम् इति। वस्तुतः गाम् एतस्मिन् वाक्ये कर्म नास्ति, कारणं तत्र विश्लेषः भवति। दुग्धस्य विश्लेषः अथवा विभागः भवति। कुतः विभागः भवति? गोः विभागः भवति। तर्हि यस्मात् विभागः भवति सः तु तत्तु किं भवति? अपादानं भवति। यस्मात् विभागः, यदा वृक्षात् पर्णं पतति, वृक्षात् पर्णं पतति इत्यत्र किं भवति? वृक्षात् पर्णस्य विश्लेषः भवति, विभागः भवति।
तस्मात् विभागस्य अवधि यदस्ति अवधि अस्ति तद् अपादानम् अस्ति। अत्र दुग्धं कस्मात् दुग्धस्य कस्मात् विभागः भवति? धेनोः गोः। तर्हि धेनोः अथवा गोः कीदृश तत्र सम्बन्धः भवति? अपादानं भवति। अपादानं भवति। ध्रुवोपाये अपादानम् इति अपादानं भवति। परन्तु अत्र किं नास्ति? अत्र अपादानकारकस्य विवक्षा नास्ति। गोस्तु अवधित्वात् किं भवति? अपादानत्वं। तस्य अपादानसंज्ञा अस्ति। वस्तुतः अस्यां क्रियायां गोः स्थानं नाम गोः सम्बन्धः नाम अस्मिन् वाक्ये कीदृशसम्बन्धः? अपादानकारकत्वेन सम्बन्धः अस्ति, परन्तु विवक्षा नास्ति। तथा प्रयोगः भवति। भाषायाः शैली अस्ति एषा। किमर्थम् एवम् इति प्रश्नः नास्ति। अत्र एकैकस्याः भाषायाः एकैका शैली भवति, शैलीविशेषः एषः। तस्मात् एवं किमर्थं वदति इति न, तस्मात् तादृशप्रश्नः न भवति। तदपादानत्वस्य अविवक्षायाम् अकथितं च इति सूत्रेण कर्मत्वं विवक्ष्यते। कर्मत्वं विवक्ष्यते। तत्र कस्य अविवक्षायाम्? अपादानत्वस्य अविवक्षायां कर्मत्वम् अनेन विवक्ष्यते। कर्मसंज्ञा कर्मविवक्षा भवति। कर्मविवक्षा भवति चेत् तत्र किं भवति? अतः एव गोः अप्रधानकर्मत्वम् इति वदति। अप्रधानकर्मत्वम् अथवा गौणकर्मत्वम् इति उच्यते। किमर्थं? तद् मुख्यं कर्म अथवा प्रधानं कर्म नास्ति। अत्र अपादानम् अस्ति, परन्तु केवलम् अपादानस्य अविवक्षायाम् अत्र कर्मसंज्ञा आगता अनेन सूत्रेण। तस्मात् अप्रधानकर्मत्वम्। तस्मात् अस्मिन् वाक्ये गौ किं भवति? तत्र गौणकर्म भवति। ततः उभयत्रापि तत्र किं भवति? द्वितीया विभक्ति तु समाना अस्ति। प्रधानं कर्म वा भवतु अप्रधानं कर्म वा भवतु, द्वितीया विभक्ति तु कर्मणि द्वितीया इति सूत्रेणैव भवति। तद् कर्तुरीप्सितं कर्म। तदनन्तरं यदा अनीप्सितकर्म भवति चेदपि द्वितीया विभक्ति कर्मणि द्वितीया इति सूत्रेण भवति। कारकविधायकसूत्रेषु भेदः भवति। प्रथमं कर्तुरीप्सितं कर्म इति वयं दृष्टवन्तः। तदनन्तरं कारकविधायकसूत्रं तथायुक्तं च अनीप्सितम् इति अनीप्सितकर्म इति वयं दृष्टवन्तः। इदानीम् इदं तृतीयं विवरणमस्ति। तृतीयं कर्म कीदृशकर्म अस्ति? गौणकर्म अथवा अप्रधानकर्म इति अस्ति। अप्रधानकर्म इति अस्ति। तर्हि एवं द्विधा तत्र एवं द्विधा भवति। भवन्तः एतत् किमपि स्क्रीन् मध्ये किमपि न कुर्वन्तु कृपया। एतस्य रेकार्डिङ्ग् अपि भवति। ततः उभयत्रापि द्वितीया कर्मणि द्वितीया इति सूत्रेण भवति इति अत्र समन्वयः। इदानीं गोपालः गां दोग्धि पयः इत्यत्र वयम् इदानीं सम्पूर्णं दृष्टवन्तः। तत्र किमस्ति? इदानीं पूर्णविवरणं दृष्टवन्तः। ततः उभयत्रापि कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया भवति, कर्मणि द्वितीया इति भवति। गोः यदि गोः अपादानत्वस्य विवक्षा अस्ति इति भवन्तः चिन्तयन्तु। इदानीम् अपादानस्य विवक्षा नास्ति। वस्तुतः यदि विवक्षा अस्ति इति चिन्तयतु, तर्हि कथं भवति वाक्यम्? एवं प्रयोगः न कर्तव्यः इति नास्ति। तद् विवक्षा अस्ति। यः वक्ता भवति तस्य इच्छा। अथवा द्विकर्मकप्रयोगेणैव भाव्यम् इति नास्ति। प्रयोगं करोति चेत् कथं भवति? गोपालः गोः पयः दोग्धि इति प्रयोगः सम्भवति। तस्मिन् स्थाने गां पयः दोग्धि इति प्रयोगः इदानीम् अस्ति, कारणं कर्मणः अविवक्षा अस्ति इति कृत्वा। तर्हि गोः इत्यस्य स्थाने गाम् इति भवति अस्मिन् वाक्ये। किमर्थम्? अकथितं च इति नियमानुसारं। यदि
यदि अपादानकारकस्य अविवक्षा अस्ति चेत् इति तस्य कथनस्य आशयः। इति एतावदस्ति एतस्य विवरणम्। एवम् अपरम् उदाहरणमपि वयं पश्यामः। अत्र पश्यतु, द्वित्रि उदाहरणानां विवरणं पश्यामः, तदनन्तरं पुनः वयं पूर्वं पुनः मूलग्रन्थं प्रति गच्छामः। अत्रापि पश्यतु, वामनः बलिं याचते वसुधाम् इति उदाहरणमस्ति। वामनः बलिं याचते वसुधाम् इति अत्र अस्ति। भवन्तः द्रष्टुं शक्नुवन्ति, अत्र किं किम् अस्ति? बलिम् इति अस्ति, अनन्तरं तत्र वसुधाम् इति अपि अस्ति। वामनः याचते, तर्हि किं याचते? याचते, याज धातोः अर्थः किमस्ति? याज धातोः अर्थः एवमस्ति, यस्य कस्यापि समीपं यदस्ति तद् अस्मभ्यं ददातु इति अस्ति याचनस्य अर्थः। यदा परस्वत्व निवृत्तिपूर्वक स्वस्वत्व उत्पत्तिरूपं फलम् इत्युक्ते अन्यस्य स्वत्वमस्ति तत्र। इदानीं भवत्सु कस्यापि हस्ते किमपि पुस्तकमस्ति, अहं वदामि तद् इदानीं भवतः स्वत्वमस्ति, तस्य उपरि परस्वत्वम्। अहं पृच्छामि तद् मह्यं ददातु, तर्हि तस्य आशयः कः? तद् इदानीं परस्वत्वमस्ति, तत्र तत् स्वस्वत्वं भवति, अर्थात् इदानीं तद् मम भवति, स्वस्वत्व उत्पत्तिरूपं फलं भवति। तर्हि एवं तत्र परस्वत्व उत्पत्ति परस्वत्व निवृत्तिपूर्वक पुनः स्वस्वत्व उत्पत्तिरूपं फलं भवति, तदनुकूलः व्यापारः च इति याच धातोः अर्थः भवति। एवं याच धातोः अर्थः। तर्हि तत्र पश्यामः, तत्र किं स्वस्वत्व उत्पत्तिरूप फलाश्रयत्वात् तत्र किम् इच्छति? वसुधा, भूमि। भूमि इदानीं कस्य अस्ति? अन्यस्य अस्ति। वामनः महाबली अस्ति, तस्य अस्ति भूमि। वामनः किं पृच्छति? भवतः अधीने यद् भूमिरस्ति तत् मह्यं ददातु। तर्हि स्वस्वत्व उत्पत्तिरूप फलाश्रयत्वं कुत्र अस्ति? वसुधा, भूमि तत्र अस्ति। तद् मुख्यकर्म भवति। वसुधा मुख्यकर्म, तेन कर्तुरीप्सिततमं कर्म इत्यनेनैव कर्मत्वं भवति तत्र। अतः वसुधायाः मुख्यकर्मत्वं, कारणं सः तदिच्छति। इदानीं कुतः इच्छति? बले महाबली अस्ति, बलेः तु अवधित्वात् अपादानत्वम्, अर्थात् कुतः विभागः भवति तस्य? बलेः समीपात्। बलेः समीपात् तस्य विभागः भवति, स्वसमीपम् आगच्छति। तर्हि बलेः तु अवधित्वात् तत्र किं भवति? अपादानत्वं भवति। बलि तत्र अपादानमस्ति। तद् अपादानत्वस्य अविवक्षायां कर्मत्वम् अनेन विवक्ष्यते। अनेन सूत्रेण तत्र कर्मत्वं विवक्ष्यते। तर्हि किं भवति? बलेः अप्रधानकर्मत्वं भवति। तर्हि पदे वाक्ये कर्मद्वयं, वसुधा इति वसुधा इति तत्र किं भवति? मुख्यकर्म, प्रधानकर्म। बलेः इति अपादानमस्ति, तर्हि बलेः अप्रधानकर्मत्वं बलिवति। ततः उभयत्रापि द्वितीया भवति। कर्मणि द्वितीया इति सूत्रेण अपादानत्वम् एव यदि विवक्ष्यते, तदा यदि अपादानत्वमेव विवक्ष्यते तर्हि कथं वाक्यं भवति? वामनः बलेः वसुधां याचते इति प्रयोगः भवति, इति सम्भवः भवति। परन्तु बलेः इत्यस्य स्थाने अविवक्षातः कर्मसंज्ञा भवति अनेन सूत्रेण। तर्हि तत्र द्वितीया विभक्ति भवति, बलिं वसुधां याचते इति प्रयोगः भवति। अत्रापि बलिम् इति शब्दस्य अकथितं च इति सूत्रेण, तस्मात् कर्मसंज्ञा, कर्मसंज्ञोत्तरं कर्मणि द्वितीया इति सूत्रेण तत्र द्वितीया विभक्ति भवति इति द्वितीयम् उदाहरणम्। तृतीयम् उदाहरणं पश्यामः। पान्थः माणवकं पन्थानं पृच्छति इति अग्रिमं वाक्यम्। पान्थः माणवकं पन्थानं पृच्छति।
अस्मिन् वाक्ये भवन्तः एतानि उदाहरणानि भवतां मूलग्रन्थे अस्ति एव। पान्थः माणवकं पन्थानं पृच्छति। पृच्छ धातुः अस्ति अत्र। पृच्छ धातोः कः अर्थः? जिज्ञासितव्य अर्थज्ञानरूपं फलम्। पृच्छति इति कदा पृच्छा भवति? यत्र जिज्ञासा भवति तत्र पृच्छा भवति। जिज्ञासा नास्ति चेत् पृच्छापि नास्ति। तस्मात् जिज्ञासितव्यं भवति किमपि। किं? जिज्ञासितव्यम् अर्थज्ञानम्। अर्थात् यस्य जिज्ञासा भवति अवगन्तुं तादृश अर्थज्ञानरूपं फलम् अस्ति। तदनुकूलः किं? कः व्यापारः? केन पथा गन्तव्यम् इति अभिलाषादिरूपव्यापारः। तत्र व्यापारः एवं भवति, मया केन मार्गेण गन्तव्यं। कश्चन कुत्रचित् गच्छति पान्थः, तर्हि तस्य कुत्रचित् चतुष्पथम् आगत्य केन मार्गेण गन्तव्यम् इति सः न जानाति। तस्य जिज्ञासा अस्ति, मया केन मार्गेण गन्तव्यम्। तर्हि तत्र कश्चन माणवकः दृष्टः, बालकः दृष्टः। तं बालकं पान्थः पृच्छति। किं पृच्छति? पन्थानं पृच्छति। तर्हि तत्र मुख्यकर्म नाम किं भवति? ज्ञानरूपफलाश्रयत्वात् पथः कर्तुरीप्सितं कर्म इत्यनेनैव कर्म भवति। कर्मसंज्ञा भवति तस्य, कारणं तस्य जिज्ञासा कुत्र अस्ति? मार्गे अस्ति। पन्थानं पृच्छति, मार्गज्ञानं प्राप्तुम् इच्छति। तर्हि ज्ञानरूपफलाश्रयत्वात् विषयता सम्बन्धेन, विषयरूपमस्ति तत्र, तत्र विषयता अस्ति रूपं। तत्र वस्तुतः किमपि द्रव्यं नास्ति। यदा वसुधां पृच्छति अथवा गां दोग्धिपयः इत्यत्र सर्वत्र द्रव्यसम्बन्धः अस्ति। अत्र द्रव्यसम्बन्धः नास्ति, अत्र विषयता सम्बन्धः। तस्मात् कर्तुरीप्सितं कर्म इत्यनेन तत्र कर्मत्वं भवति। कर्तुरीप्सितम् इति कर्मत्वं भवति। माणवकस्य तु अवधित्वात्, माणवकः अवधि अस्ति, तस्मात् पृच्छति खलु। तस्मात् माणवकः ज्ञानं ददाति। तत्र माणवकस्य तु अवधित्वात् अपादानत्वं। तद् अपादानत्वस्य अविवक्षायां कर्मत्वम् अत्र अनेन विवक्षते। अतः माणवकस्य किं भवति? अप्रधानकर्मत्वं भवति। ततः उभयत्रापि द्वितीया भवति। अपादानत्वमेव यदि विवक्षते तदा माणवकात् पन्थानं पृच्छति इति प्रयोगः सम्भवति। अपादानत्वमेव यदि विवक्षते तदा माणवकात् पन्थानं पृच्छति इति प्रयोगः तत्र सम्भवति। माणवकात् इति तत्र अपादानस्य तत्र पञ्चमी भवितुमर्हति इति तत्र प्रयोगः भवति। इतोपि गुरुः बालं धर्मं ब्रूते इति अपरं वाक्यम्। अत्रापि तस्य विश्लेषणं पश्यामः। ब्रूधातु ब्रूते इत्यस्य यद् वदति तस्य अर्थः कः? ज्ञानरूपं फलम्। तदनुकूलः शब्दप्रयोगरूपः व्यापारः। रैट्? तस्य वाक्यार्थः एवं, शब्दबोधः एवमस्ति। तत्र ब्रूते इत्यस्य फलं किमस्ति? ज्ञानं, ज्ञानरूपं फलं। यः कोऽपि वा किमपि भवति वदति ततः किमपि ज्ञानमस्ति, तदर्थमेव वदति। चायमानयतु इति चायमानयनस्य तत् ज्ञानमस्ति, ज्ञानरूपं फलमस्ति। तदनुकूलः शब्दप्रयोगः ब्रूते इत्यत्र व्यापारः। तर्हि अत्र पश्यतु, विषयतासम्बन्धेन ज्ञानरूपफलाश्रयत्वात् धर्मस्य कर्तुरीप्सितमं कर्म इत्यनेन कर्मत्वं भवति। अत्र धर्मं ब्रूते इति अस्ति। धर्मस्य मुख्यकर्मत्वम् अस्ति अस्मिन् वाक्ये। धर्मस्य मुख्यकर्मत्वं। बालस्य तु कर्मभूत धर्मेण अभिप्रेयमाणत्वात् सम्प्रदानत्वम्। अर्थात् तस्मै सः अभिप्रेतः अस्ति। अर्थात् ज्ञानं कस्मै ददाति? बालाय ददाति। ज्ञानं बालाय ददाति। कर्मणायम् अभिप्रैति स सम्प्रदानं। कर्मणायम् अभिप्रैति स सम्प्रदानं। तस्मात् बालाय धर्मं यच्छति, धर्मं ब्रूते इति वस्तुतः। इत्युक्ते बालः अत्र
संप्रदानं भवति अस्यां क्रियायां। परन्तु संप्रदानत्वस्य अविवक्षायां बालस्य अनेन कर्मत्वं भवति। ततः उभयत्रापि कर्मणि द्वितीया इति द्वितीया विभक्ति भवति। बालस्य यदि संप्रदानत्वेन विवक्षा भवति तर्हि किं भवति? गुरुः बालाय धर्मं ब्रूते इति प्रयोगः सम्भवति। एवं प्रयोगः भवति, बालाय गुरुः धर्मं ब्रूते इति बालाय इति भवति। तत्र संप्रदाने चतुर्थी, संप्रदानार्थे चतुर्थी विभक्तिः भवति इति तस्य कथनस्य आशयः। इतोपि एकमस्ति, उदाहरणानि बहूनि सन्ति अत्र, एवं किञ्चित् कानिचन। कृषीवलः अजां ग्रामं नयति इति उदाहरणं। कृषीवलः अजां ग्रामं नयति इति अस्ति। तत्रापि एवमस्ति, नी धातु, नी धातोः अर्थः प्राप्तिरूपं फलं, नयति प्राप्ति भवति, तदनुकूल योग्य मार्गसंयोजनादिरूप व्यापारश्च इति अस्ति। तत्र प्राप्तिरूपफलाश्रयत्वात् अजायाः तत्र किं भवति? कर्तुरीप्सितमं कर्म इत्यनेनैव तत्र कर्मत्वं भवति, कर्मत्वं भवति। अजायाः आधारत्वात् ग्रामः अधिकरणं, ग्रामः वस्तुतः अधिकरणं भवति, कारणं तस्य आधारः अस्ति। ग्रामस्य अधिकरणत्व विवक्षायाम् अधिकरणत्व अविवक्षायाम् अनेन कर्मत्वं भवति। ततः उभयत्रापि द्वितीया इति कर्मणि द्वितीया इति सूत्रेण। यदि ग्रामस्य अधिकरणत्वं विवक्षते तदा कृषीवलः ग्रामे अजां नयति इति प्रयोगः सम्भवति। तत्र अधिकरणार्थे अधिकरणार्थस्य विवक्षा नास्ति, अधिकरणकारकस्य विवक्षा नास्ति, तस्मात् अत्र किं भवति? तस्मात् अत्र कर्मकारकत्वम् अकथितं च इति सूत्रेण तत्र भवति। एवं तस्य एतादृशप्रयोगाः तत्र भवन्ति। तर्हि एतस्य कश्चन नियमः, तर्हि सर्वेषु वाक्येषु एवं प्रयोगः भवति वा इति प्रश्नः अस्ति। तर्हि तस्य उत्तरमपि अस्ति। सर्ववाक्येषु सर्वेषामपि क्रियापदानां प्रयोगे तथा नास्ति। तर्हि एतेषां क्रियापदानां प्रयोगे अयं विषयः भवति। कानि कानि क्रियापदानि? दोग्धि, याचते, पचति, दण्डयति, रुणद्धि, पृच्छति, चिनोति, ब्रूते, शास्ति, जयति, मध्नाति, मुष्णाति, नयति, हरति, कर्षति, अनन्तरं वहति। एतेषां धातूनां प्रयोगे भवति सामान्यतः अकथितकर्मत्वम्। तस्मात् एते धातवः शास्त्रे द्विकर्मकाः इत्युच्यन्ते। एतदर्थकधातवः, केवलम् एते धातवः न, एतदर्थकाः अन्येपि धातवः। उदाहरणाय याचते इत्यस्य स्थाने भिक्षते इति प्रयोगं करोति चेदपि तत्रापि अकथितकर्म भवति। किमर्थं? धातोः अर्थः स्वीकरणीयः, अर्थप्रधान अस्ति विवरणं, केवलं शब्दप्रमाणता अत्र नास्ति, शब्दप्रमुख्यता नास्ति, अर्थस्य मुख्यता अस्ति। याचते इति क्रियापदस्य प्रयोगे वा, याचते इत्यर्थे वर्तमानानाम् अन्येषां धातूनां प्रयोगे वा अयं नियमः सम्भवति इति। एतदर्थकधातवः अपि द्विकर्मकाः एव इति वाक्यस्य अर्थः। यथा भिक्षते, तदा पश्यतु, तत्र ब्रूते इत्यस्य स्थाने भाषते इति भवति, अथवा वक्ति इति भवति। तत्र सर्वत्र एवमेवं स्वीकरणीयम्। एते धातवः अत्र दत्ताः सन्ति। तत्र कारिकायां किमस्ति? दुह, दुह्याच्, पच्, दण्ड, रुधि, प्रच्छि, चि, ब्रू, शास, जि, मथ, मुषां कर्मयुक् स्यात् अकथितं तथा स्यात् नी, ह्र, कृश, वह इति।
तत्र पूर्वं तत्र कानिचन पूर्वतन तत्र दुह याच पच दण्ड रुधि प्रच्छि चि ब्रू शास जी मथ मुष इति 12 धातवः तत्र पूर्वं सन्ति। तदनन्तरं नी ह्र कृश वह इति 4 धातवः आहत्य 12 अनन्तरं पुनः 4 मिलित्वा 16 धातवः एतादृश द्विकर्मक धातवः सन्ति। 16 धातवः इति न 16 बेस् धातवः तेषां धातूनाम् अर्थे विद्यमानानाम् अन्येषां धातूनां प्रयोगेऽपि भवति। इत्युक्ते आहत्य धातुसंख्या अधिका भवति, परन्तु बेस् इति मूलार्थः इति मूलार्थः एतेषां स्वीकरणीयम्। एतेषु अर्थेषु वर्तमानानाम् अन्येषां धातूनां प्रयोगे अपि तत्र किं भवति, द्विकर्मक प्रयोगाः भवन्ति इति एतस्य सारांशः अस्ति। इदानीं वयं एतावत् वयं दृष्ट्वा इदानीं वयं तत्र अस्माकं पूर्वतन वैयाकरणसिद्धान्तकौमुद्यां वयं टेक्स्ट् मध्ये गच्छामः। इदानीं भवन्तः केवलम् एकवारं पठन्ति तर्हि सर्वम् अवगच्छन्ति। पश्यतु, अकथितं च इति सूत्रम्। अकथितं च इति सूत्रे अग्रे गच्छामः। अकथितं च इति द्विपदं सूत्रं, तत्र कर्तुः इति अनन्तरं कर्म इति कर्तुः इति अत्र दत्तं, कर्म इति अनुवर्तते। अस्मिन् कुत्रचित् मुद्रणदोषाः सन्ति। कर्म इति अनुवर्तते तत्र पूर्वसूत्रात्। तदनन्तरं पुनः आगडारात् एका संज्ञा इति अधिकारः भवति। अस्तु नाम पश्यतु, सिद्धान्तकौमुद्याम् अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति तत्र सूत्रस्य अर्थः। एतदस्माभिः चर्चितम्। अकथितं च यत् कारकं तत् कर्मसंज्ञं भवति इति अस्ति। तत्र केन अकथितम्? अपादानादि विशेषकथापि परिगणनं कर्तव्यम्। अपादानादि विशेषकादिभिः तदा किमपि अस्ति। दुहि याचि रुति प्रच्छि चि भ्रू शास एतत् अत्र विवरणमस्ति। एतस्मिन् विवरणे किञ्चित् कुत्रचित् मुद्रणे दोषाः दृश्यन्ते, तस्मादहं तत्र अधिकं न वदामि। वयं मूलग्रन्थादेव पश्यामः। तत्र पश्यतु, अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति सूत्रार्थः। सूत्रस्य पूर्णविवरणं मया इदानीं कृतम्। अपादानादिविशेषैः अविवक्षितं यत् कारकं कर्मसंज्ञं स्यात् इति उक्तम्। अपादानविशेषैः इत्यस्य तत्र विवरणं दत्तम्। अपादानं, संप्रदानम्, अधिकरणम्, अनन्तरं कर्म, करणं, कर्ता, हेतुः इति कारकसप्तकम् इति। हेतुरपि कारकेण अन्तर्भूतमस्ति, तदनन्तरं पश्यामि। तदेतद् यदा अपादानत्वादिविशेषात्मना न विवक्षितं, किन्तु सम्बन्धसामान्यात्मनैव तदा कर्मसंज्ञैकम् इत्यर्थः इति। तत्र किञ्चित् नटस्य गाथां शृणोति इत्यादि उदाहरणं तदहं विवरणम् अनन्तरं करिष्यामि। इदानीं पश्यतु, दुह्याच् पश् दण्ड रुधि प्रच्छि छि भ्रू शास जिमतमुषां कर्मयुक् स्यादकथितं तथा स्यान्निहृकृष्वहाम् इति अस्ति। तत्र पश्यतु, तस्य विवरणं दुहादीनां 12 तथा नीप्रभृतीनां 4 कर्मणा यद्युज्यते तदेव अकथितं कर्म इति परिगणनं कर्तव्यम् इत्यर्थः, अन्यत् न। तत्र पश्यतु, केषां केषां दुहादीनां 12 नी ह्र कृश वह नी प्रभृतीनां 4 कर्मणा यद्युज्यते तदेव अकथितं कर्म इति परिगणनं कर्तव्यम् इत्यर्थः। तेषाम् अर्थे वर्तमानानामपि भवति इति इतोपि अग्रे वदति। इदानीं पश्यतु, एकैकम् उदाहरणं पश्यतु। गां दोग्धि पयः, एतस्य पूर्णं विवरणं मया
कृतं भवन्तः तत् जानन्ति। द्वितीयम् उदाहरणमस्ति बलिं याचते वसुधाम्। एतस्यापि वयं तत्र चर्चां कृतवन्तः, तत्र उदाहरणम् उक्तम्। तृतीयमस्ति अविनीतं विनयं याचते इति द्वितीयम् उदाहरणमस्ति। तत्र किमस्ति? याचते इति अस्ति, अविनीतं विनयं याचते। पूर्वं तत्र किमस्ति? वसुधाम् इति द्रव्यमासीत्, अत्र विनयम् इति विषयः अस्ति इति भेदः अस्ति द्वयोः मध्ये। पूर्वं वसुधां याचते इत्यत्र किम् आसीत्? वसुधां याचते इत्युक्ते द्रव्यसम्बन्धः, द्रव्यसम्बन्धः आसीत्। अत्र तथा नास्ति। तत् कथमस्ति? कश्चन अविनीतः, अभ्युपगमप्रार्थना अत्र याचेः अर्थः। अभ्युपगमनम् अर्थात् समीपम् आगन्तुम् अथवा किञ्चित् उत्तमव्यवहारं करोतु इति, तदेव अभ्युपगमत्वम् इति किमस्ति? परस्परम् उत्तमव्यवहारः इति अभ्युपगमत्वम्। तर्हि तत्र अभ्युपगमप्रार्थना याचेरर्थः। कथमस्ति? तस्य विवरणं दत्तमस्ति तत्र। यदा कश्चित् बलवान् किं करोति? कश्चित् बलवान् अविनीतः दुर्बलं कञ्चित् बाधते, तदा दुर्बलम् अधिकृत्य इदं वाक्यं प्रवृत्तम्। अविनीतकर्तृकं विनयकर्मकम् अभ्युपगमं प्रार्थयते इत्यर्थः। वाक्यार्थः एवमस्ति। तत्र किमस्ति? तत्र विनयं याचते, विनयं याचते इति अस्ति। तत्र विनयं याचते इत्यत्र अविनीतं विनयं याचते, तत्र अभ्युपगमप्रार्थना याचेरर्थः। तत्र केन कर्तृकमस्ति? अविनीतकर्तृकमस्ति। अर्थात् कश्चित् बलवान् अविनीतः दुर्बलं कञ्चित् बाधते, तथा दुर्बलम् अधिकृत्य इदं वाक्यं प्रवृत्तं। दुर्बलविषये एतं वाक्यं अर्थात् अविनीतकर्तृकं विनयकर्मकम् अभ्युपगमं प्रार्थयते। अविनीतकर्ता अस्ति, अविनीतः अत्र कर्ता अस्ति, तर्हि कर्तुः कर्मत्वविवक्षा अस्ति। तत्र अविनीतद्वारा दुर्बलस्य उपरि विनयव्यवहारः अभ्युपगमः भवतु इति याचना। तर्हि तेन विनयं केन करणीयम्? उत्तमव्यवहारः अभ्युपगमः केन करणीयः? अविनीतेन करणीयः। तर्हि अविनीतः अस्मिन् वाक्ये कर्ता अस्ति, कर्तृकारकम् अस्ति। परन्तु कर्तृकारकस्य अत्र विवक्षा नास्ति। कर्तृकारकस्य विवक्षा नास्ति इति कारणेन तत्र किं भवति? तत्र अविनीतकर्तृकम् इत्यर्थे कर्मसंज्ञा भवति। अकथितं च इति अविनीतम् इति मुख्य इति गौणकर्म भवति, अविनीतम् इति गौणकर्म भवति, अप्रधानं कर्म भवति, विनयम् इति तत्र प्रधानं कर्म भवति। अत्र पक्षभेदः अस्ति। केचन आचार्याः अविनीतसम्बन्धिकम् इत्यपि प्राचीनाः आचार्याः वदन्ति। अर्थात् कर्तृत्वं नास्ति, सम्बन्धं दर्शयति इत्यपि अस्ति। तत्र एनिवे तत्र अविनीतशब्दः अस्मिन् वाक्ये अविनीतशब्दः तत्र किं भवति? गौणं कर्म भवति। विनयशब्दः अस्मिन् वाक्ये मुख्यं कर्म भवति। उभयत्रापि कर्मणि द्वितीया इति सूत्रेण द्वितीया विभक्ति भवति इति एतस्य वाक्यस्य आशयः। पुनः अग्रिम उदाहरणमस्ति तण्डुलान् ओदनं पचति इति वाक्यं। पच धातु, ओदनं पचति, पच धातु अस्ति। पच धातोः अर्थः वयं पूर्वं बहुवारं चर्चां कृतवन्तः। विक्लित्य अनुकूल व्यापारः पचेरर्थः। तप्तोदक प्रस्वेदनजनित प्रशिथिलावयवकत्वम् आत्मकं मृदुविशदत्वं विक्लित्तिः। एतदपि मया पूर्ववर्गे उक्तं। विक्लित्तिः नाम किम्? विक्लित्तिः नाम तप्तोदक प्रस्वेदन जनित प्रशिथिलावयवकत्वम् अवयवकत्वात्मकं मृदुविशदत्वं विक्लित्तिः। मृदु भवति, अन्न ओदनं चावल तत् मृदु भवति। मृदु भवति केवलं मृदु इति न, मृदु अपि भवति, बृहदाकारः अपि भवति। तस्मादेव वयं जानीमः न, एक लघुपात्रं परिमितं वयं तण्डुलं स्थापयामः, पञ्चपात्रपरिमितम् ओदनं भवति, तदेव मृदुविशदत्वम् इति। तर्हि तप्तोदक प्रस्वेदनजनित प्रशिथिलावयवकत्वात्मकं मृदुविशदत्वं विक्लित्तिः। तया ओदनाख्य द्रव्यान्तरं
प्रकृतिभूतेषु तण्डुलेषु समवेतं निष्पद्यते इति स्थितिः। तर्हि कुतः भवति तत्? तण्डुलात् भवति। ओदनं पचति। ओदनं पचति इति विक्लित्तिसमवायसम्बन्धः तण्डुलेषु वर्तते। विक्लित्तिः तण्डुले वर्तते। ओदने तु तत्र जन्यजनकभावः भवति। अर्थात् तण्डुलैः ओदनं करोति इत्यर्थः। तण्डुलैः ओदनं करोति इति तत्र आशयः। तण्डुलेन ओदनं करोति इति वयं पश्यामः। तत्र किं भवति? ओदनम् इति मुख्यकर्म। ओदनं पचति। ओदनं पचति इति मुख्यकर्म भवति। तण्डुलं वस्तुतः मुख्यकर्म न भवति। तण्डुलं तु तत्र किं भवति? एकं तु तत्र जन्यजनकसम्बन्धः इति भवतु, अन्यथा तत्र किं भवति? तद् तण्डुलमिति तस्य करणम् इति भवतु, साधनम् इति भवतु। साधनमपि भवितुमर्हति। तण्डुलस्य ओदनस्य कृते साधनमपि भवितुम्। सामान्यतः जन्यजन कारणं तण्डुलमिति भिन्नं तु न भवति। यदा लेखन्या लिखति इव तण्डुलैः ओदनं पचति इति तु न भवति। तत्र भेदः अस्ति। किमर्थं भेदः अस्ति? कारण लेखन्या लिखति इति लेखनी भिन्नं, लेखः भिन्नः भवति। अत्र तथा नास्ति। तण्डुलमेव ओदनरूपेण परिवर्तते। तर्हि तत्र किमस्ति? तदेव प्रकृतिभूतेषु तथा ओदनाख्यद्रव्यान्तरम्, अर्थात् वयं तण्डुलम् इति एकं द्रव्यम्, ओदनम् इति अपरं द्रव्यम्। तर्हि किमस्ति? ओदनाख्यद्रव्यान्तरं प्रकृतिभूतेषु तण्डुलेषु समवेतं निष्पद्यते इति स्थितिः। अर्थात् तत्रैव अस्ति। ओदनं कुतः बहिः न आगच्छति? ओदनं तु तण्डुलेव वर्तते। तत्र केवलं किं भवति? शिथिलावयव संयोग विशेषात्मिका विक्लित्ति समवाय संबंधेन तण्डुलेषु वर्तते। ओदने तु जन्यजनक भावेन वर्तते। तत्र एव अस्ति सम्बन्धः। तण्डुलैः प्रकृतिभूतैः ओदनं करोति इत्यर्थः। तत्र किं भवति? तण्डुलः वस्तुतः समवायिकारणं भवति। कारणं तद्विना न भवति। तण्डुलसमवायिकारणिका अन्तत् समवेत ओदनजनिकां विक्लित्तिं निर्वर्तयति इत्यर्थः। तत्र व्यापारफलं विक्लित्तिं प्रति जन्यतया आश्रयत्वात् ओदनः प्रधानं कर्म। पश्यतु, स्पष्टमस्ति। तत्र व्यापारफलं किमस्ति? विक्लित्ति। तद्विक्लित्तिं प्रति जन्यतया कुत्र तद्भवति? जन्यम् अर्थात् सम्बन्धः ओदने भवति। क्रियया आप्तुम् ईप्सिततमः, क्रियया आप्तुम् ईप्सिततमः ओदनमस्ति। अर्थात् सम्बन्धः ओदनेन सह, क्रियाफलेन सम्बन्धः। तर्हि ओदनः प्रधानं कर्म। तदुद्देश तादृश ओदनजनिकां विक्लित्तिं प्रति समवायित्वेन आधारत्वात् तण्डुलानां गुणकर्मत्वम् इति तद्विवक्षायां तत्र किं भवति? गुणकर्मत्व विवक्षायां तत्र द्वितीया भवति। अर्थात् ओदनजनिकां विक्लित्तिं प्रति समवायित्वेन एकया दृष्ट्या हेतुः भवतु अथवा समवायित्वं भवतु, समवायित्वेन आधारः भवतु इति तेन कारणेन तत्र तण्डुलस्य किं भवति? गौणत्वं भवति। तण्डुलस्य मुख्यत्वं न भवति। तण्डुलस्य समवायित्वेन आधारः भवति। तत् समवायित्वेन आधारः। तण्डुले एव परिवर्तनं भवति, तस्मात् आधारः भवति। तण्डुलेषु परिवर्तनं भवति, विक्लित्तिः भवति। तण्डुलेषु विक्लित्तिः भवति कृत्वा ओदनं भवति। तस्मात् समवायि इति किमर्थं समवायिकारणम् इति वदति? समवायिकारणमिति पृथक् कर्तुं न शक्यते। तण्डुलात् ओदनं पृथक् कर्तुं न शक्यते। तण्डुलमेव ओदनं भवति। तस्मात् समवायिसम्बन्धः तत्र। तर्हि समवायित्वेन आधारत्वात् तत्र किं भवति? तण्डुलानां गुणकर्मत्वम् इति तद्विवक्षायां द्वितीया। तण्डुलसम्बन्धिनीम् ओदनजनिकां विक्लित्तिं निर्वर्तयति इति तु प्राचीनाः। प्राचीनानाम् आचार्याणां मते तत्र किञ्चित् भेदः। ते कथं तस्य वाक्यार्थं कुर्वन्ति? तण्डुलसम्बन्धिनीम् ओदनजनिकां विक्लित्तिं निर्वर्तयति। ओदनजनिका ओदन उत्पादिकां विक्लित्तिं पाकं निर्वर्तयति इति प्राचीनानां तत्र व्याख्यानमस्ति। एवं तत्र किमस्ति?
किं भवति तण्डुलान् ओदनं पचति इत्यत्र ओदनम् इति मुख्यकर्म अथवा प्रधानं कर्म तस्य कर्तुरीप्सिततमं कर्म इति सूत्रेण कर्मसंज्ञा भवति कर्मणि द्वितीया इति सूत्रेण द्वितीया भवति अस्मिन् वाक्ये समवायि आधारत्वेन समवायित्वेन आधारत्वेन अस्ति तण्डुलः परन्तु तण्डुलस्य तद्विवक्षा नास्ति इति कृत्वा कर्मविवक्षा भवति कर्मसंज्ञा भवति अकथितं च इति सूत्रेण परन्तु गुणकर्म भवति इति कृत्वा तस्मात् पुनः किं भवति अकथितं च इति सूत्रेण कर्मसंज्ञा भवति तत्रापि कर्मणि द्वितीया इति सूत्रेण तत्र किं भवति कर्मसंज्ञा द्वितीया विभक्ति भवति अग्रिमम् उदाहरणम् एकैकधातोः एकैकम् उदाहरणं तत्र दत्तमस्ति अतः दुः अभवत् याच अभवत् पच अभवत् अग्रिमधातुः अस्ति दण्ड दण्डधातुः गर्गान् शतं दण्डयति कश्चन राजा राजा भवतु राजा किं करोति दण्डयति कं दण्डयति किं दण्डयति शतं दण्डयति दण्डधातु दण्डयति इत्युक्ते कः अर्थः दण्डयति इत्युक्ते ग्रहणानुकूलव्यापारार्थकः अस्ति अत्र शतं दण्डयति इत्युक्ते तस्य आशयः किमस्ति तस्य किं यदा वयं वदामः खलु यदा यदा फैन् इति इंग्लिश् भाषायां वदति विलम्बशुल्कम् इति वदति विलम्बशुल्कम् इति वदति इत्युक्ते फैन् अथवा यः कोऽपि वा केनापि अपराधः कृतः तर्हि तस्मात् फैन् स्थापयति दण्डः तर्हि तत्र सर्वत्र कीदृशः भावः ग्रहणानुकूलव्यापारः तस्य गर्गाणां समीपे गर्गाः किमपि अपराधं कृतवन्तः तर्हि गर्गेभ्यः किं स्वीकुर्वन्ति 100 सुवर्णनाणकं निष्कं दण्डरूपेण स्वीकुर्वन्ति इत्यर्थः 100 इति 100 रूप्यकाणि वा भवतु 100 सुवर्णमुद्रा वा भवतु 100 डॉलर वा भवतु किमपि वा भवतु तत्र 100 इत्यस्य तस्य आशयः एवमस्ति तर्हि तत्र ताडनादिना गर्गेभ्यः सुवर्ण 100 गृह्णाति इत्यर्थः यदि स्वस्थतया न यच्छन्ति सम्यक् न यच्छन्ति तर्हि किं कुर्वन्ति ताडनादिकं कृत्वा स्वीकुर्वन्ति इति तत्र 100 प्रधानकर्म अस्ति किमर्थं ताडनादि व्यापार प्रयोज्य ग्रहण विषयत्वात् ताडनादिकं कृत्वा किं प्रयोजनं 100 स्वीकरोति तर्हि प्रयोज्यं 100 प्रयोज्य ग्रहण विषयत्वात् किं भवति 100 प्रधानकर्म गर्गाः अवधि गर्गाणां सम्प्रदानत्वं गर्गाणां तु सम्प्रदानत्वम् अत्र किमर्थं तेभ्यः स्वीकरोति खलु तद्धनं तस्मात् अत्र किमस्ति ताडनादिव्यापारप्रयोज्य ग्रहणविषयत्वात् 100 प्रधानकर्म गर्गाणां तु तद्ग्रहण अवधिकत्वात् गुणकर्मत्वं ग्रहणं नाम किमस्ति परकीयद्रव्यस्य परस्वत्वनिवृत्तिपूर्वकं स्वीकरणम् इत्यर्थः तत्र स्वस्वत्वविश्लेषे गर्गाणाम् अवधित्वात् अपादानत्वं गर्गः वस्तुतः तत्र अवधि अस्ति तदापि तत्र किं भवति अवधित्वम् अस्ति चेदपि अत्र तस्य अविवक्षा अस्ति तस्मात् अपादानकारकं न कर्मकारकं भवति तत्र एतस्य अकथितं च इति सूत्रेण कर्मसंज्ञा तत्र कर्मणि द्वितीया इति द्वितीया तर्हि अस्मिन् वाक्ये 100 इति प्रधानं कर्म गर्गान् इति अप्रधानं कर्म अथवा गौणं कर्म इति एतावत् वयं तिष्ठामः शान्तिमन्त्रेण अलङ्कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः।